जगज्जनिस्थे मलयालयाभ्याम् अगण्यपुण्योदयभाविताभ्याम् त्रिशिरोजातनिवेदिताभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् विपत्तमस्तोमविकर्तनाभ्याम् विशिष्टसम्पत्तिविवर्धनाभ्याम् नमज्जनाशेषविशेषदाभ्याम् नमो नमः श्रीगुरुपादुकाभ्यः समस्त दुस्तर्क कलंक पंकापनोदन प्रौढ़ जलाशयाभ्याम् निराश्रयाभ्याम् निखिलाश्रयाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् तापत्रयादित्यकरार्दितानाम् छायामयीभ्याम् अतिशीतलाभ्याम् आपन्न संरक्षण दीक्षिताभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् यतो गिरो प्राप्य धिया समस्ताः क्रियानिवृत्ता स्वयमेव नित्याः ताभ्याम् अजेष अच्युतभाविताभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् ये पादुका पञ्चकमादरेण पठन्ति नित्यं प्रयताः प्रभाते तेषां गृहे नित्य निवासशीला श्रीदेशिकेन्द्रस्य कटाक्षलक्ष्मीः